व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटितरुचिरे पुण्डरीके निषण्णः अम्लांः श्रीरमृतवृषदैरंशविप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। साम्प्रतं पूरणरपरः इति सूत्रस्य व्याख्यानं प्रचलति। तत्र भूयान् विचारः सञ्जातः। तस्मिन् विचार प्रसंगे तत्र एतस्य विषये यः विचारः अधुना यावत् सञ्जातः तत्र प्रथमः विचारः आसीत् पूर्णरपरः इति सूत्रविषये, यदत्र एतस्य सूत्रस्य कः अर्थः स्यात्। उस्थाने अणे भवति रपरश्च अथवा उस्थाने अणच अनर्च अण एव भवति रपरः। एवं रूपेण अयं विचारः सञ्जातः। अनन्तरम् अणग्रहणस्य किं प्रयोजनम् इत्यपि विचारः सञ्जातः। पश्चाच्च एकादेशस्य उपसंख्यानमितिरीत्या अत्र एकादेशः कथं भवेत्, तत्र किं स्यात् इत्यस्मिन् विचारः सञ्जातः। अनन्तरं तत्रैव तत्र ये दोषाः तत्र दत्ताः तेषां विचारः सञ्जातः। अनन्तरम् एतस्य सूत्रस्य प्रत्याख्यानविषयेऽपि काचन चर्चा सञ्जाता। तत्र भ्रातृस्पुत्रगणं ज्ञापकम् एकादेशनिमित्ता शत्रुप्रतिषेधस्य इत्यनया रीत्या तस्य समाधानोक्तं वर्तते। अधुना विचारः भवति किं पुनः रयं पूर्वान्ता आयुषित पराधि आयुषित अभक्तः। यत्र रपरः भवति स कस्य अवयवः भवति? पूर्वभागस्य अवयवः भवति अथवा परभागस्य पूर्वस्य आद्य अन्त्यावयवः भवति, परस्य आद्यवयवः भवति, अथवा अभक्तः तिष्ठति, अर्थात् न पूर्वस्य अन्त्यावयवः न च परस्य आद्यवयवः। किं स्यात् तत्र? तत्र प्रश्नः भवति, विचारस्य जायते कः अयं पूर्वान्तः स्यात्, कथं वा अयं पूर्वान्तः स्यात्, कथं वा परादि स्यात्, कथं वा अभक्तः। तात्पर्यं यत् वर्तते यत् पूर्वान्त अर्थात् पूर्वान्तावयव स्वीकारे कश्च लाभः कश्च दोषः, एवमेव परस्य आद्यवयव स्वीकारे कः दोषः कश्च लाभः, एवं अभक्तत्व स्वीकारे कः दोषः कश्च लाभः। तो अत्र उच्यते यद्यन्त इति वर्तते ततः पूर्वान्तः, अथादि इति वर्तते ततः परादि, अथ उभयो निवृत्तं ततो अभक्तः। यतो गुणरपरः इत्यत्र न तु अन्त शब्दस्य कथनं वर्तते न च आदि शब्दस्य कथनं वर्तते। अतः अत्र अन्त्यावयवत्वं कथम् एतस्य स्यात् अथवा पराद्यवयवत्वं कथं स्यात्
यथा उभयो हि सतिर्नास्ति तर्हि अभक्तत्वं भवति न वा भवति इति विचारणीय विषयः वर्तते। प्रश्नः भवति कश्चात्र विशेषः, अर्थात अयं रेफः यः विधीयमानस्य प्रयुज्यमानस्य अणः सन् प्रवर्तते, रपरः सन् प्रवर्तते, यः अण तत्र निश्चितः यः अर आर इर उर एवं रूपः तत्र अन्त्यावयो भवतु, आद्पराद्यवयवो भवतु, अभक्तो वा भवतु, अत्र कः विशेषः इति प्रश्नः। कश्चात्र विशेषः इत्यनेन भाष्यकारः पृच्छति। एतस्मिन् विषये वार्तिककारः वदति अभक्ते दीर्घलत्वयगभ्यस्त स्वरहलादिशेष विसर्जनीय प्रतिषेधः प्रत्ययाव्यवस्था च। यदा एतस्य भक्तत्वं स्वीक्रियते तर्हि एते दोषाः भवन्ति। दीर्घं न भवति, दीर्घः न भवति, लत्वं न भवति, अभ्यस्तस्वरः न भवति, हलादिशेषः न भवति, विसर्जनीयः न भवति, प्रत्ययस्य अव्यवस्था च तिष्ठति। कथम् एते सर्वे दोषाः तत्र भवन्ति विचार्यते। यद्यभक्तः दीर्घत्वं न प्राप्नोति, घीः पूः, अत्र व्रोरुग्धाया दीर्घः इति सूत्रेण तद् दीर्घः भवति। रेफान्तस्य वान्तस्य च धातोः रेफान्तस्य वान्तस्य धातोः तत्र उबधाय भूतस्य अचः दीर्घः भवति। अत्र रेफवान्तस्य धातुरि दीर्घत्वं न प्राप्नोति, यतोहि अत्र रेफान्तः यः धातुः स्यात्, अर्थात् सः अन्त्यावयवः रेफः स्यात्, तदैव उबधा भूतस्य अच अत्र दीर्घत्वं स्यात्, भ्रोरुधाय दीर्घः इत्यादि सूत्रेण। अतः अत्र दीर्घत्वं न स्यात्। एतस्मिन् विषये किञ्चित् समाधानं पूर्वपक्षिणा दीयते। किं पुनः कारणं रेफ वकाराभ्यां धातुर्विशेष्यते न पुनः पदं विशेष्येत, रेफ वकारान्तस्य पदस्य इति स्वरूपं स्यात्। यतोहि गिर इत्यवस्थायां पुर इत्यवस्थायाम् अत्र गिर इति स्वरूपं पुर इति स्वरूपं यद् भवति, अत्र ग्री धातोः प्री धातोः यदा क्युप प्रत्ययः भवति तदा ऋत उत इति सूत्रेण अत्र ग्री धातोः क्युपि सते ऋतु इति सूत्रेण अत्र इत्त्वम् उर्नप्रः इति रपरः भवति, तेन गिर इति रूपं जायते। उदोष्ठ पूर्वस्य इस सूत्रेण अत्र उत्तम जायते, तेन पुर इति भवति प्री धातोः उर्नप्रः इति रपरे सति। यदा एवं स्वरूपम् एतस्य स्वीक्रियते यत् रेफान्तं यत् पदं वकारान्तं यत् पदं तस्य उपधाभूतस्य अचः दीर्घः भवति। तो यदा इत्थं क्रियते तर्हि गिर इति पुर इति, यतोहि गिर धातु ग्री धातु प्री धातु यदा अत्र क्युप् प्रत्यये अनुबन्धलोपे कृते सति इत्त्वेरपरे कृते सति प्री इत्यत्र उत्त्वेरपरे कृते सति गिर पुर इति भवति प्रातिपदिकत्वात् सुविभक्ति तस्य अन्याभ्युः सूत्रेण लुकि सति पदत्वं गिर इत्यत्र पुर इत्यत्र आगच्छति। तो रेफान्तं यत् पदं तत्र वकारान्तं यत् पदं तद तस्य उपधाभूतस्य अचः दीर्घः इति अर्थः स्वीक्रियते। तर्हि अत्र अभक्तत्वेपि अत्र दीर्घः भवितुम् अर्हति, तेन गीः पुः इति सिद्ध्यति। अत्र एवं रूपः अर्थः कथम् एतस्य सूत्रस्य न स्वीक्रियते इति प्रश्नः। तत्र उच्यते एतादृशः अर्थः न कर्तुं शक्यते, नैवं शक्यं
कथम इहापि प्रसज्येत अग्निः वायुः, अर्थात अग्नि शब्दात् वायु शब्दात् सुविभक्तौ सत्यां तस्य अनुबंधलोपे ऋत्वे अग्निर वायुर इत्यवस्थायाम् अत्रापि रेफान्तं पदम् अग्निरा वायुं तत्र वायुर इति भवति। अत्रापि उबधाभूतस्य च उकारस्य इकारस्य च दीर्घे सति अग्निः वायुः इति रूपं स्यात्। अतः एवं तत्र अनिष्टं रूपस्य आपत्ति भवति इति कृत्वा एतादृशः अर्थः न स्वीकर्तुं शक्यते। तदा उच्यते भवतु न, तत्र वायुः इत्यत्र दीर्घः न भवतु, अग्निः इत्यत्र दीर्घः न भवतु, तदर्थम् अत्र एवं रूपः अर्थः न क्रियते। किन्तु तत्रापि एकः उपायः वर्तते। कश्च उपायः सः? अत्र उच्यते एवं तर्हि रेफवकाराभ्यां पदं विशेषयिष्यामः धातुना एकम, तो रेफ वकाराभ्यां पदं विशेषयिष्यामः अधातुना एकम। तात्पर्यं किं भवति? रेफवान्तस्य पदस्य इको दीधातोः, अर्थात अत्र एवं भवति रेफ वकाराभ्यां पदं विशेषयिष्यामः। रेफान्तं वकारान्तं च यत् पदं तस्य पदस्य इकः धातोः, तो धातोः यः इक् भवति तस्य दीर्घः भवति। धातुना इकं, धातुना इकं विशेषयिष्यामि इत्यर्थः। तो रेफवकारान्तस्य पदस्य धातो यः उबधाभूतः इक् तस्य दीर्घः भवति। अत्र अग्निवायु इत्यत्र धातोः उबधाभूतः इक् नास्ति, अतः अत्र दोषः न भवितुमर्हति। फलतः अत्र न कश्चन दोषः। तदा उच्यते एवं भूतोऽपि प्रयोगः वर्तते यः धातु सम्बन्धः इक् भवति। यथा प्रियं ग्रामणि, तत्र प्रियं ग्रामणि, प्रियः ग्रामणि यस्मिन् कुले तत् प्रिय ग्रामणि कुलम् इति भवति। प्रियं ग्रामणि कुलम् अस्य, प्रियं ग्रामणि कुलम् अस्य इति विग्रहे प्रिय ग्रामणिः इति भवति। प्रियं ग्रामणि अर्थात ग्रामणि कुलम् अस्य इति प्रिय ग्रामणिः। एवमेव प्रियः सेनानी यस्य असौ प्रिय सेनानी। अत्र किमस्ति? अत्र रेफान्तं यत् पदम् एवं भूतं पदं प्रिय ग्रामणि, प्रिय ग्रामणिर प्रिय सेनानिर इति भवति। अत्र यह धातु संबंधी इक्, अत्र धातु भवति नि इति उभयत्र नि प्रापणे धातु, तत्र नि इति रूपं तस्य। तो तथा भूतस्य इकः नि घटकः इकारः उबधाभूतः यः वर्तते तस्य दीर्घः स्यात्। एवं रूपेण अर्थस्वीकारे ब्रो रूपधायात् इति सूत्रस्य। अतः अयं दोषः आपतत्येव। तस्मात् धातुरेव विशेष्यते, धातौ च विशेष्यमाणे इह न प्राप्नोति। यदा धातु विशेष्यते तदा प्रियग्रामणि इति, प्रियसेनानि इति, अग्निरिति, वायुरिति इत्यत्र सर्वत्र धातुत्वं नास्ति इति कृत्वा केवलं धातुः क्रियते। केवलं धातुत्वं तत्र नास्ति, अतः एतस्य सूत्रस्य प्रवृत्तिर्न न जायते। गेः पुरुः इत्यैव प्रवर्तते सूत्रमिदम्। अतः अयं दोषः भवति अवक्तत्वे। लत्वविषयेऽपि दोषः। लत्वविषये अत्र प्रयोगः भवति निजे गिल्यते इति प्रयोगः। निजे गिल्यते इति प्रयोगः कुत्र भवति? अत्र नि पूर्वक धातुः वर्तते ग्री धातुः।
तत्र यङ् प्रत्ययः भवति। तो ग्री ग्री जग्रि इति भवति, जग्रिय। तो जग्रिय इत्यवस्थायाम् अत्र किं भवति, अत्र तत्र अभ्यासस्य इत्वे एवं नास्ति, तत्र ग्रि इति धातुः वर्तते। अत्रात् यङ् सति अत्र गुणे कृते गुणयङ् लुकः इति सूत्रेण गुणः भवति। तत्र तत्प्रवाद्य अत्र ऋत इति धातुः अत्र इत्त्वं जायते, तेन गिर् इति जायते। अनन्तरम् अभ्यासादिकार्ये कृते सति तत्र अभ्यासस्य गुणे सति जे गिर् इति भवति, जे गिर् य ते गुरोयङ् इति सूत्रेण रेफस्य लत्वं भवति, तेन जे गिल्यते इति रूपं भवति। गर्हितं गिलति इति जे गिल्यते। घुमास्था गापस्य इति सूत्रेण इत्त्वं गुणः इत्यादि कार्यं तु तत्तु अन्यत्। तो जे गिल्यते इति विषये अत्र किं, यतो हि ग्रोयङ् इति सूत्रं कथ्यते गिरतेः रेफस्य लत्वं स्यात् यङ्, चात् ग्री धातोः अवयवभूतः यः रेफः तस्य लत्वं भवति। अयं तु रेफः अभक्तः तर्हि लत्वं न स्यात्। इत्येव भाष्यकारः कथयति लत्वं च न सिद्ध्यति, जे निजे गिल्यते, अत्र नि इति उपसर्गः वर्तते। तो ग्रोयङ् इति लत्वं न प्राप्नोति, अयं दोषः। तत्रोच्यते नैष दोषः, अर्थात अयं दोषः न भवितुमर्हति। कथं, ग्र इत्यनन्तरं योगे एषा षष्ठी। तो ग्रह इति अनंतर योगे एषा षष्ठी, अनंतर योगा एषा षष्ठी, अर्थात अनंतर योगा, अर्थात अनंतर शब्द व्यवहित वाची, अनंत शब्द व्यवहित वाची अर्थात व्यवहित योगे षष्ठी वर्तते। तो अत्र ग्रह इत्यत्र यदा अवयव षष्ठी, तो ग्र इत्यव्यवहितस्य रेफस्य तत्र लत्वं भवति। तो तेन अत्र अव्यवहित रेफत्वं जायते, अर्थात यङ्गाव्यवहित पूर्वत्व विशिष्टस्य रेफस्य लत्वं भवति, तेन अत्वलत्वं स्यात्, अतः कश्चन दोषः नास्ति। तत्रापि उच्यते भवतु नाम अत्र एवं भूतः विचारः, किन्तु एवमपि स्वर जे गिल्यते। तो स्वर जे गिल्यते अत्रापि स्वर इति घटकस्य रेफस्यापि तत्र स्यात्, तत्रापि अव्यवहितत्वं वर्तते। अत्र स्वर घटकस्य यः रेफः तस्यापि स्यात्। तदा उच्यते एवं तर्हि यङानन्तर्यं विशेषयिष्यामः, अर्थात तो तत्र यङ् अव्यवहित पूर्वत्व विशिष्टस्य रेफस्य लत्वं भवति, तेन स्वर जे गिल्यते इत्यत्र स्वर घटकस्य रेफस्य अत्र न स्यात्। एवं तर्हि यङा आनन्तर्यं विशेषयिष्यामः, अर्थात यङानन्तर्यम् अर्थात यङ् अव्यवहित पूर्वत्व विशिष्टस्य रेफस्य लत्वं भवति इति। तो तदा अत्र दोषः स्यात्, यतो हि यङाव्यवहित पूर्वत्व विशिष्टः यः ग्री धातुः तस्य रेफस्य लत्वं यदा एवं उच्यते, तो तस्य अवयवभूतस्य रेफस्य लत्वं अवयवत्वं न तत्र दोषः स्यात्। अथवा ग्रह इति पंचमी, ग्रह इति पंचमी अत्र स्वीक्रियते। तो ग्रह इति पंचमी यदा स्वीक्रियते तर्हि अत्र तो ग्री इत्यव्यवहित परः या यङ् तस्य अवयवभूतस्य यङ् तदव्यवहित पूर्वत्व विशिष्टस्य रेफस्य लत्वम् एवं स्वीकारे, तदा अयं दोषः जायते। फलतः तस्य दोषस्य निवारणार्थम् अत्र अभक्तत्वम् एतस्य न स्वीकरणीयम्। यक् स्वर विषये चिन्तनं वर्तते। यक् स्वरश्च न सिद्ध्यति, गीर्यते स्वयमेव पूर्यते स्वयमेव अचः कर्तृयक् इत्येष स्वरो न प्राप्नोति रेफेण व्यवहितत्वात्। अत्र अयं दोषः आपतितः।
अचः कर्तृयक इति सूत्रम् एतस्य अर्थः भवति उपदेशे जनतानां कर्तृयक परे आदिः उदात्तः उदात्तो वा। तो अत्र गीर्यते स्वयमेव पूर्यते स्वयमेव इत्यत्र अत्र कर्तृयक अत्र यते इत्यत्र यक वर्तत एव तस्मिन् परे अत्र आदिभूतः यः गी घटकः ईकारः पू घटकः ऊकारः तस्य अत्र उदात्तत्वं न स्यात्। कथं? मध्ये रेफस्य व्यवधानात्। तो रेफस्य व्यवधान सत्वात् यतोहि यकारादि प्रत्याव्यवहित पूर्व कर्तृर्थक यकारादि प्रत्याव्यवहित पूर्वत्व विशिष्टस्य तत्र अचः आदि उदात्तः भवति। उपदेशे जनतानां कर्तृयक परे आदि उदात्तः इति तु अस्ति सूत्रार्थः एव। अजन्तानाम् अत्र अजन्तत्वं नास्ति यतोहि मध्ये रेफस्य व्यवधानं वर्तते। लूयते केदारः स्वयमेव यथा अत्र भवति अत्र तथा वर्तते। कर्तृर्थक यकार प्रत्याव्यवहित पूर्वत्व विशिष्टः अजन्तः धातुः भवति लू इति तस्य आदि उदात्तः भवति किन्तु पूर्यते गिर्यते तथा नास्ति रेफस्य व्यवधानात्। कथं तत्र स्यात्? तदा उच्यते भाष्यकारः आम् दोषः तु आयाति तथापि अयं दोषः किञ्चित्करः। कथं? स्वरविधौ व्यञ्जनम् अविद्यमानवद् भवति। अत्र स्वरविधानं वर्तते अतः व्यञ्जनं यद् रेफः वर्तते तस्य व्यवधानमपि अव्यवधानं स्यात्। अत्र तत्र अभावत्वारोपः स्यात्। अविद्यमानवद्भावः इत्यस्य नाम किम्? अविद्यमानवद्भावः। तस्य सत्ताभावः तत्र आरोप्यते। तेन यक प्रत्याव्यवहित पूर्वत्व विशिष्टः अजन्तः भवति गी इति पू इति तस्य तत्र उदात्तत्वं स्यादेव तत्र न कश्चन दोषः। अभ्यस्तस्वर विषय अभ्यस्तस्वरश्च न सिद्ध्यति। माहि स्मते पिपरुः माहि स्मते बिभरुः अभ्यस्तानामादिः अत्र सूत्रं वर्तते। तेन अत्र अनित्यजादौ लसार्धातुके परे अभ्यस्तानाम् आदिः उदात्तः भवति इति सूत्रार्थः। तो अनित्यजादौ लसार्धातुके परे तो अनिटि अजादि यह ला सार्वधातुकः। अत्र कः ला सार्वधातुकः वर्तते? पिपुरुहि अत्र जस् एवमेव तत्र तिप्तस् झि इति वर्तते। अत्र झि झि स्थाने अत्र उस् आदेशः तत्र अत्र अभ्यस्ततात् अति इति भवति उ इति भवति उस् इति। तेन प्री उस् तत्र द्वित्वे यतो लिट् लकारस्य तत् रूपं द्वित्वादिकार्ये सति प्री प्री पप्री इत्ते पी पी प्री इति भवति प्री प्री उस्। अत्र गुणे सति पीपर उस् पीपरुस् इति भवति। अत्र अभ्यस्तत्वं वर्तते पीप इत्यत्र अभ्यस्तानाम् उभयभ्यस्तम् इति सूत्रेण अत्र अभ्यस्तसंज्ञा जायते। अभ्यस्तानाम् आदिकः पी घटकः उकारः। तो अत्र सूत्रार्थः यः वर्तते अनित्यजादौ लसार्वधातुके परे अभ्यस्तानाम् आदिः उदात्तः भवति। तत्र अनित्यजादि लसार्वधातुकः भवति उस् इति। तस्मिन् परे अभ्यस्तानाम् आदिः तत्र अव्यवहित पूर्वः पीप इति बीभ इति न भवति मध्ये रेफस्य व्यवधानात्। अतः अत्र पिपरुः बिभरुः अभ्यस्त सूत्रे उदात्तता न स्यात् इति दोषः भवति। भाष्यकारः कथयति अत्रापि न दोषः नैष दोषः स्वरविधौ व्यञ्जनम् अविद्यमानं भवति इति नास्ति व्यवधानम्।
तत्र व्यवधानं न भवति रेफस्य सत्त्वेपि तदं तेषाम् अविद्यमानवद्भावात्। तत्र अन्यः दोषः भवति हलादिशेषः। हलादिशेषश्च न सिद्ध्यति ववृते ववृधे अभ्यस्यस्य इति हलादिशेषः न प्राप्नोति। अत्रापि तथैव वर्तते। ववृते इत्यत्र व्री वर्णे इति धातुः अत्र किं भवति? अत्रापि ववृते इत्यत्रापि अभ्यासस्य अवयवस्य अत्र व्री इत्यत्र अभ्यासे अत्र अत्वे रेफे सति वर्वृते वर्वृधे इति भवति। अत्र हलादिशेषः न स्यात्। कथं न स्यात्? यतो हि अभ्यासस्य आदिर्हल शिष्यते अन्यः लुप्यते। आदित्वमेव नास्ति तत्र वर इत्यत्र, तत्र हलादिशेषः न स्यात्। अतः अयं दोषः वर्तते। विसर्जनीयः विसर्जनीयस्य प्रतिषेधो वक्तव्यः। नारकुटः नारपत्यः अत्र खर्वस्य विसर्जनीयः इत्यत्र विसर्गः प्राप्नुयात्। तो विसर्जनीयः प्राप्नोति। यतो अत्र खर् परे वर्तते कु घटकः ककारः, नारपत्यः इत्यत्र प इति घटकः पकारः। तस्मिन् खर् परे अथ रेफस्य विसर्गः स्यात्। खर्वसान् विसर्जित विसर्जनीयः प्राप्नोति, विसर्गः स्यात्। एवं भूताः एते दोषाः दत्ताः। एवं प्रत्यय व्यवस्था च न सिद्ध्येत्। प्रत्यये व्यवस्था न प्रकल्प्यते। गिरतः गिरतः अत्र रेफः अभक्तः वर्तते। अभक्तत्वात् सह रेफः अपि अभक्तः प्रत्ययोपि। तो प्रत्ययोपि तत्र कथं तत्र व्यवस्था न प्रकल्प्यते। यथा कीर्तः इत्यत्र एकवचने किरति नित्यत्वात् पूर्वीकरणः। अत्र अकृते विकरणे गुणः प्राप्नोति, किन्तु कृते तु इत्त्वम् इति द्विवचने द्वयोरपि नित्यत्वात् परत्वात् इत्त्वं। तत्र रेफः अभक्तत्वात् न धात्ववयवः न च विकरणावयवः। तो सही धातोः परः विधीयते, अतः विकरणात् परः रेफः, तदापि अणः परो न स्यात् इति व्यवस्था। तो द्वयोः, अतः द्वयोः कार्य द्वयोः तत्र स्थितिर्न भवति। अथ व्यवहिते परशब्दः प्रवृत्ति तथा ही संहिता व्यवस्था न प्रकल्पेत इति प्रत्ययस्य अव्यवस्था जायते। एते दोषाः ये सन्ति, यद्यपि तत्र दोषद्वयं भगवता भाष्यकारेण तत्र समाहितं, किन्तु अन्य दोषाः सन्ति इति कृत्वा अयम् अभक्तः न भवितुम् अर्हति। एवं तर्हि पूर्वान्तः करिष्यते इति विचारः भवति। अयं रेफः पूर्वान्तः भवति। उच्यते पूर्वान्तेर्वधारणं विसर्जनीय प्रतिषेधो यक् स्वरश्च। एतस्य रेफस्य पूर्वान्तत्वं स्वीक्रियते। तर्हि व्रवधारणं विसर्जनीय प्रतिषेधो यक् स्वरश्च एतद्दोषः स्वीक्रियते। तत्र यदि पूर्वान्तः रोः अवधारणं, रोः अवधारणं कर्तव्यं। रोः सुपि, रोरेव सुपि नान्यस्य। अतः रोः यः सुप् वर्तते तस्यैव तत्र रो सुपि इत्यनेन तत्र कार्यं भवति, अन्यस्य न भवति इत्यर्थः। एवं विचारः अत्र प्रवर्तते। अत्र यद् भवति तत्र रोः सुपि इति विषये तत्र चिन्तनं क्रियते। रोः सुपि इति यत् सूत्रं वर्तते
तत्सूत्रम कथयामि भवति। तो रोह सुपित सूत्रम सप्तमी बहुवचने रोरे विसर्जनीयः नान्यस्य रेफस्य इति तत्र प्रकल्पयति। तो अनेन किं जायते? सर्पिषु धनुषु अत्र तु स्यात्, परन्तु गीर्षु पूर्ष इत्यत्र न स्यात्। यतोहि सर्पिषु धनुषु इत्यत्र यः रेफः तस्य यः विसर्गः सः कीदृशः विसर्गः वर्तते? सः रोह विसर्गः भवति। तस्य रोह विसर्गस्य अत्र षत्वं स्यात्। गीर्षु पूर्ष इत्यत्र यः रेफः स रोह रेफः नास्ति। अस्माद् हेतोः अत्र ऋत्वादिकार्यं न स्यात्। यतोहि रोसुप् यत् सूत्रं वर्तते सः तत्र नियमयति, कथयति। सः सप्तमी बहुवचने रोरेव विसर्जनीयः नान्यरेफस्य। तो अत्र गीर्षु पूर्ष इत्यत्र यः रेफः सः रेफः तत्र अभक्तः वर्तते। नहीं, पूर्वान्तः चेत् भवति, पूर्वान्तः पूर्वस्य अवयवश्चेत् भवति, तर्हि अत्र विसर्जनीयः न स्यात्। नान्यरेफस्य इति कथं वदति? तेन अत्र षत्वं न भवति। अतः अत्र इह मा भूत् गीर्षु पुरुष इति एवं रूपेण अत्र दोषः भवति। परादौ अपि सति अस अवधारणं कर्तव्यं चतुर्षु इत्येवमर्थम्। अर्थात यदा पूर्वान्तः परादिः क्रियते तो परादौ अपि सति अवधारणं कर्तव्यम्। किम् अवधारणं? चतुर्षु इत्येवमर्थम्। अतः चतुर्षु इत्यस्य सिद्धिः स्यात्। अग्रे उच्यते विसर्जनीय प्रतिषेधः। विसर्जनीयस्य च प्रतिषेधो वक्तव्यः। कुत्र? नार्कुटः नारपत्यः। अत्रापि खर्वस्य विसर्जनीयः प्राप्नोति रेफस्य। तत्र परादित्वात् यदा मन्यते तदा न भवति। उच्यते परादावपि विसर्जनीयस्य प्रतिषेधः वक्तव्यः। परादित्व स्वीकारेपि अत्र वर्तव्यः। तेन किं भवति? किमर्थं? नार्कल्पिरित्येवमर्थम्। यदा नार्कल्पि इति स्थितार्थ विसर्जनीयः न स्यात्। कल्पिपद संघात भक्तोऽसौ नो सहते अवेश पदान्ततां विहन्तु इति विसर्जनीयः प्राप्नोति। तो कल्पिपद संघात भक्तः असौ यह शब्दः वर्तते सः अवयवस्य पदान्तां विहन्तुं नो सहते इति विसर्जनीयः अत्र प्राप्तः भवति। तस्य अत्र प्रतिषेधः वक्तव्यः इत्यर्थः। तेन विसर्जनीयः न स्यात्। यक्स्वरश्च न सिद्ध्यति। गीर्यते स्वयमेव पूर्यते स्वयमेव। अत्रापि अचः कर्तृयक् इस सूत्रेण अत्र स्वरः प्राप्नोति, स न भवति। भाष्यकारः कथयति नैष दोषः उपदेशे इति वर्तते। अर्थात् उपदेश समये तत्र यः यक्स्वरः भवति तस्य विषय निषेधः भवति। अतएव नैष उपदेशे वर्तते, अयम् उपदेशः नास्ति। अथवा पुनरस्तु परादि, अथवा एतस्य पुनः परादित्वम् उच्यते यत् परस्य अवयवः अयं रेफः भवेत्। तदा उच्यते परादावकार लोपौ त्वपुक् प्रतिषेधश्च
चङ्ग्युपधा ह्रस्वत्वमिटो व्यवस्थाभ्यास लोपो व्यस्ता तदादि अभ्यस्ततादिस्वरो दीर्घत्वं च परादित्य स्वीकारे एते दोषाः आपतन्ति केचते सन्ति परादिः स्वीकारे तत्र अकार लोपः प्रतिषेध्यः कर्ता हर्ता इत्यत्र अकारस्य लोपः प्राप्नोति तस्य प्रतिषेधः करणीयः केन सूत्रेण लोपः प्राप्नोति अतो लोपः इति सूत्रेण आर्धातुकोपदेशकाले यदकारान्तं तस्य अकारस्य लोपः स्यात् तत्र अकारस्य लोपः प्राप्नोति कुत्र कर्ता इत्यत्र क घटकः अकारः हर्ता इत्यत्र ह घटकः अकारः तस्य लोपः प्राप्नोति उच्यते अत्र अयं दोषस्तु नास्ति कथम् उपदेशे इति वर्तते अर्थात् उपदेशभूतः यः अकारः तस्य लोपः भवति अतः अत्र न भवितुमर्हति यद्युपदेशे इति वर्तते धिनुतः कृणुतः अत्र न प्राप्नोति उपदेशे अत्र धिनुतः कृणुतः अत्र न भवितुमर्हति अत्र किं भवति अत्र एकवचने असत्यपि अकारलोपे आद्गुणेन वा विकरणस्य वा गुणे पररूपेण धिनोति इति सिद्ध्यति तत्र न भवितुमर्हति एवं नोपदेशेन प्रकृतिः संविद्यते एतस्य विषये वदति यतोहि उपदेशग्रहणेन प्रकृतिः तत्र न संविद्यते किं तर्हि आर्धातुकम् अभिसम्बध्यते आर्धातुकोपदेशकाले यद् अकारान्तं तस्य लोपः एवं अकारलोपस्य प्राप्तिः भवितुमर्हति औत्वमपि भवति औत्वं च प्रतिषेध्यं चकार जहार आत् औडला इत्यत्र औत्वं प्राप्नोति तदा उच्यते नैष दोषः निर्दिश्यमानस्य आदेशः भवन्ति इत्येव न भविष्यति अतः निर्दिश्यमानत्वेन तत्स्वरूपं नास्ति इति कृत्वा एतत् कार्यं तत्र न प्रवर्तते यस्तर्हि निर्दिश्यते तस्य कस्मान् न भवति अर्थात यह निर्दिश्यमानस्य आदेशः भवन्ति तर्हि अत्र कथं न भविष्यति रेफेण व्यवहितत्वात् यतोहि रेफस्य व्यवधानं जायते अतः अत्र कार्यं न प्रवर्तते एवं औत् इत्यस्य एतानि उदाहरणानि सन्ति अग्रे पुक् प्रतिषेधः पुक् च प्रतिषेध्यः कारयति हारयति अत्र पुक् न भवति पदं तत्र रेफस्य व्यवधानात् एवं चङ्ग्युपधा ह्रस्वत्वं चङ्ग्युपधा ह्रस्वत्वं च न सिद्ध्यति अचीकरत् अजीहरत् अत्र नौ चङ्ग्युपधा इत्यनेन सूत्रेण तत्र ह्रस्वत्वं न प्राप्नोति इटो व्यवस्था इडागम व्यवस्था च न सिद्ध्यति इटस्य व्यवस्था न कल्पते आतस्तरित आस्तरिता आस्तरिता निपरिता इडापि परादिः रेफोपि अत्र इडादित्वं भवति परादित्वमपि जायते रेफोपि विधीयते तेन आस्तरिता निपरिता इति अत्र भवति तत्र व्यवस्था न कल्पते अर्थात् इडागम व्यवस्था तत्र न प्रकल्पिता भवति एवं अभ्यासलोपश्च वक्तव्यः बभृते बभृते अत्र अभ्यासस्य इति हलादिशेषः न प्राप्नोति अत्र अभ्यासलोपः भवति अभ्यस्तस्वरश्च न सिद्ध्यति कथं मास्महिते पिपरुः मास्महिते बिभरुः अत्र अभ्यस्तानाम् आदिसूत्रेण अत्र उदात्तः भवति अजाद्लसारधातुके स्वरः प्राप्नोति इत्यर्थः एवमेव तादिस्वरश्च न सिद्ध्यति प्रकारता प्रहर्तुम् अत्र तादि प्रत्ययः वर्तते तस्य अत्र प्रत्ययस्य तत्र हानि तत्र एवं अत्र किं जातं यत् तादिस्वरश्च न सिद्ध्यति तादिस्वर प्रकारता प्रहर्तुम् इत्यत्र यः स्वरः न सिद्ध्यति तादौ च निति कृत्यतौ इत्येश्वरो न प्राप्नोति इत्यर्थः केन स्वरेण तादौ च निति कृति अनेन तत्र कर्ता न प्राप्नोति अत्रापि कथ्यते नैष दोषः अत्रापि कश्चन दोषः नास्ति उक्तमेतत् एतत् व्याख्यानं सञ्जातमासीत् पूर्वमेव
कृदुपदेशे वा तात्पर्यार्थम ईडावर्थम एवं तादृशः विचारः अत्र विहितः। तत्रोच्यते दीर्घत्वं न सिद्ध्यति। गीः पूः अतरेवान्तस्य ततो तस्य दीर्घत्वं न स्यात् यदा एतस्य परादित्वं स्वीक्रियते। एवं रूपेण किञ्चित् समाधानमत्र दत्तं वर्तते। अधुना अत्र सूत्रम् आगतं वर्तते अलोन्त्यस्य इति सूत्रम्। अलोन्त्यस्य सूत्रं षष्ठी निर्दिष्टोत्तस्याल आदेशः स्यात् इति सूत्रस्य अर्थः वर्तते। षष्ठी स्थाने योगात् इति षष्ठी स्थाने इति अनुवर्तते। येन षष्ठी निर्दिष्टोत्तस्याल आदेशः स्यात् इत्यर्थः इति भवति। अत्र विचारः प्रवर्तते। कः विचारः? अलोन्त्यस्य सूत्रे यत् अलः उच्चारणं वर्तते तर्हि तस्य का आवश्यकता? अथ किमिदम् अलग्रहणम् अन्त्यविशेषण आहुष्यत् आदेशविशेषण। अन्त्यग्रहणं वर्तते किम् आदेश तत्र विशेषणभूतस्य अन्त्यस्य महापुरुषस्य तत्र ग्रहणं करणीयम्। आहुष्यत् आदेशविशेषणम् इत्या अलग्रहणम् अन्त्यस्य विशेषणं भवति, आहुषित् आदेशस्य विशेषणं भवति। कस्य विशेषः भवति इति प्रश्नः। समाधानं भवति किञ्चातः कस्य विशेषणं भवति। तदा उच्यते यद्यपि अन्त्यविशेषणम् आदेशविशेषितो वा न भवति, तत्र को दोषः? अनेकाल्प्यादेशो तस्य प्रसज्येत। तात्पर्यं किं जातम् एतस्य? तो अनेकाल अपि आदेशः यः अत्र तत्र को दोषः? कानेक कालव्याप्या देशो अन्त्यस्य प्रसज्येत इति उक्तं वर्तते। यद्यपि अन्त्यविशेषणं तथापि आदेशः अविशेषितो भवति। आदेशः अविशेषितः स्यात्। तत्र को दोषः? अनेकालपि आदेशः अन्त्यस्य प्रसज्येन। एवं भूतः अत्र विचारः भवति। अग्रे अत्रैव विचार्यते यद्यन्त्यविशेषणम् आदेशः अविशेषितः भवति तत्र को दोषः? अन्त्यग्रहणं क्रियते तत्र आदेशः अविशेषितः भवति, तो तस्य अविशेषिते सति कः दोषः मुख्यरूपेण भवति इति अनेकाल्सित सर्वस्यापि आदेश अत्र उच्यते यदि पुनः अलन्त्यस्य इत्युच्येत तत्र अयमप्यर्थः अनेकाल सर्वस्य इत्यनेन वक्तव्यं भवति। इदं नियमार्थं न भविष्यति। इदं विवाहार्थं इदं नियमार्थं भविष्यति। अलेव अन्त्यस्य भवति नान्यस्य। अवे एवं अत्र विचारः आपतितः। एवं अन्त्यः अविशेषतः भवति। नैव तत्र स्वात्। तो एवं किंच अत्र किं जायते? यद्यन्तविषयण आदेशः विशेषतो भवति तत्र कोऽसः अनेकाल्यपि आदेशः अन्तस्य प्रसज्येत। यदि पुनः अलन्त्यस्य इत्युच्यते तत्र अपि अयम् अर्थः स्यात्। अनेकाल्सि सर्वस्य इत्येतन् न वक्तव्यं भवति। तेन नियमार्थं भवति। तत्र
अम्लेच्छावान्त्यस्य भवति नान्यः। अग्रे तत्र विचारः प्रवर्तते। एवमप्यन्तो अविशेषितो भवति, अर्थात एवं रूपेण यथा वर्तते तथा तेन रूपेण अपि पदस्यापि पदस्यान्त्यावयवः एकस्य पदस्यापि तत्र अयं भवति। यदि हि पुनः अलन्त्यस्य इत्युत तत्र अयमप्यर्थः स्यात् अनेकालस्य सर्वस्य इत्येतन् न वक्तव्यं भवति। इदं नियमार्थं भविष्यति, अलेव अन्त्यस्य भवति इति नान्यः। तत्र एवं तदा उच्यते अनेकालस्य सर्वस्य इत्येतन् न वक्तव्यं भवति। इदं नियमार्थं भविष्यति, अलेव अन्त्यस्य इति भवति नान्य। अत्र एवं जातं। तत्र एतस्य सूत्रस्य निर्वाणे विषये तत्र उच्यते इदं त्रिनियमार्थम् अलेव अन्त्यस्य भवति नान्यः, अर्थात् अन्त्यस्यैव तथा भवतु, न तु अन्यस्य न भवितुमर्हति। तो एवं रूपेण इदं व्याख्यानं जातं। यतोहि अत्र अग्रेपि एक विचारः वर्तते। कः विचारः? एवमपि अन्त्यः अविशेषितः भवति। तत्र को दोषः? वाक्यस्यापि पदस्यापि अन्तस्य प्रसज्येते। वाक्यस्य यः अन्तः रे पदस्य यः अन्तः तस्य स्थाने प्रसज्येत्। अतः अन्त्यः शब्दः अविशेषितः भवति। अग्रे पुनः प्रश्नः भवति, यदि खल्वपि एष अभिप्रायः तन्न क्रियेत इति अन्त्यविशेषणे पि तत्र शक्तिः प्राप्यते। तो इत्थम् अग्रे विचारः प्रवर्तते यदि खल्वपेशः अभिप्रायः तन्न क्रियेत इति अन्त्यविशेषणेऽपि सति तन्न करिष्यते। यदा तत्र आदिविशेषणे दोषः तर्हि अन्त्यविशेषणेऽपि दोषः अस्ति। अतः न तु तत्र आद्यविशेषः क्रियते न तु अन्त्यविशेषः क्रियते। तो कथं तत्र दोषः स्यात्? डिच्चालोन्त्यस्य इत्येतन्नियमार्थं भविष्यति। डित् चालः अन्त्यस्येत्येतन्नियमार्थं भविष्यति। अत्र किमेतस्य तात्पर्यम्? अन्त्यविशेषण पक्षे ङिच्चेत्यत्र लौकिक प्रति तत्र एवं अत्र वर्तते, यदि खल्वप्येषे अभिप्रायः तन्न क्रियेत अन्त्यविशेषणेऽपि तत्र तन्न क्रियते इत्यर्थः। कथं? ङिच्चालोन्त्यस्येतन्नियमार्थं भविष्यति। गिदेव यः अनेकाल अन्त्यस्य भवति नान्यः। तो एवं रूपेण अत्र प्रतिपादितम्। अग्रे तत्र पुनः श्वः एतस्मिन् विषये वयं चिन्तनं करिष्यामः। यतोहि अत्र विचारः भिन्नः वर्तते। अतः अत्रैव विरमते। जयतु संस्कृतं, जयतु भारतम्।